कृपया। तृतीयपादस्य प्रथमम् अक्षरम् अतः न निषिध्यते। देशे भयं हितं हान्या, देशे भयं हितं हान्या, धीरापायं हसञ्जय, धीरापायं हसञ्जय, धीरापायं हसञ्जय, धीरापायं हसञ्जय। विवाह पर्यन्तं प्रपदे तिष्ठन्ति कदा विवाहितः भविष्यामि इति जनाः। विवाहात् परं पत्नीं दूषयन्ति, गार्हस्थ्यं दूषयन्ति। अपि अनुभवः भवतः? न जनाः इत्युक्तं दूषयन्ति इति बुद्ध्यैव प्रथमपुरुषः प्रयुक्तः, न तु उत्तमपुरुषः। विवाहपर्यन्तं प्रपदे तिष्ठन्ति, विवाहात् परं दूषयन्ति। अनुभवस्तु वर्तते, शाब्दोऽपि अनुभवः वर्तते। तस्मात् हेतोः अस्य औषधं किम्? अस्य रोगस्य महारोगस्य पूर्वरूपं विच्छेदनम् उत्तररूपं वाक्कीलसन्धिः न्यायालयसन्धानम् इत्युपनिषत् इत्येवं भवति। न निषिध्यते खलु? न निषिध्यते। ने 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 तकारः। तकारः। अवधानिन् तृतीयपङ्क्तौ प्रथमं गृहं 62 द्विषष्टिः। तृतीयपङ्क्तौ प्रथमं गृहं द्विषष्टिः। तृतीयपङ्क्तौ पञ्चमं गृहं पञ्चमं गृहं। अद्यावधि नोक्तं नोक्तमेव पृच्छन्ति खलु? अस्तु। अष्टाशीतिः 86 फिफ्थ हाउस थर्ड रो 88 अष्टाशीतिः षडशीतिः 86 नेता नेत्रम् इत्यादिकं वदामि इति ऊहं कृत्वा तैः निषिद्धः तकारो वर्णः। ह नेह नेह मकारः। मकारः मकारः मकारः। अवधानिनः असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतं गमय। केयं प्रार्थना? भवन्ति अद्यावधि तादृशाः प्रार्थनाः नैकाः विलसन्ति। किं कुर्मः? मा शब्दस्य लक्ष्म्यर्थोपि विद्यते इति न जानन्ति। किं कुर्मः? सर्वदा लक्ष्म्याः रूपद्वयं भवति। रूपद्वितयेन शोभिता सा नैषेधिकेन रूपेण, तदनन्तरं प्रासादिकेन रूपेण च। एवं मा लक्ष्मीः अमृतस्वरूपिणी मातृरूपिणी, तदनन्तरं निषेधविधिना अपि भवति। यथा कामः अर्षड्वर्गे अग्रणीः तथैव पुरुषार्थवर्गे तृतीयश्च एवमेव अत्रापि भवितुमर्हति। भवताम् इंगितं किम् इति तथैव भवति। यथास्मै रोचते विश्वं तथेदं परिवर्त्यते इति, यथास्मै रोचते मन्त्रः तथा यं परिवर्त्यते इति भवति। मां मा इत्यपि द्वितीयापि योजयितुं शक्यते। स्व नेहस्व नेहस्व न ईहस्व नेहस्व। ककारः। नेहस्व ककार क क क क नेहस्व ना मकारः पुनः नेहस्व नाथ अवधानिनः का का नेहस्व नाथ का
आप क्या हिंदी में बात कर रहे हैं? हाँ? नाथ का कुछ बोल रहे हैं? समागच्छेत् हिंदी च संस्कृत भवा खलु अवधानिनः भाषाणां श्लेषः न भाषाणाम् आश्लेषः विद्यते सहयोगत्वेन वकारः नेहस्वनाथ का मा चतुर्थपङ्क्तौ आम् तृतीयं गृहम् चतुर्थपङ्क्तौ तृतीयं गृहम् इदानीं भवद्भिः किं नेहस्वनाथ कामा चतुर्थपङ्क्तौ तृतीयं गृहम् ये नाथ का माँ होना चाहिए या नाथ की माँ होना चाहिए? मुझे हिंदी में कुछ तस्मिन् विषये यथा तिङन्तमूढाः पाणिनीयाः तद्धितमूढाः पाणिनीयाः इति कीकामूढाः हिन्देयाः इति वक्तुं शक्यते। एकदा अड्वाणी महोदयेन उसका उसके अलावा एवं बहुधा सर्वमपि पदं तत्र प्रयुक्तं तथा यदि तादृशाः उत्तराः एव तस्मिन् सन्दिग्धाः का वा गतिर्मादृशां दाक्षिणात्यानां पकारः नेहस्वनाथ कामार्थान् पाद अवसितः संख्या न प्राप्ता उच्यते 83 थर्ड हाउस फोर्थ रो श्री श्रीनिवास स्वविवाह योगे धनं व्ययं भूरि विचिन्त्य धीमान् धनं व्ययं भूरि विचिन्त्य धीमान् धनं व्ययं भूरि विचिन्त्य धीरः धनं व्ययं भूरि विचिन्त्य धीरः धनं व्ययं भूरि विचिन्त्य धीरः विचिन्त्य धीरः। अवधानिनः इदं पत्नी अर्थे द्वितीय शब्दः अस्ति खलु? सः नपुंसकेऽप्यस्ति किम्? आमां कलत्रं न द्वितीय शब्दः द्वितीया द्वितीयाद्वै भयं भवति इति किञ्चित् स्त्रीलिङ्गेन वर्तते द्वितीयाद्वै भयं द्वितीयं वस्तु इति तात्पर्यं तत्र वदामि स्म पूर्वं महान्तः विद्वांसः षड्दर्शिनी वल्लभाः श्रीमन्तः अनन्तरङ्गाचार्य महोदयाः यदा भारतीयविद्याभवने नैकवर्षाणि षड्दर्शनानि तथा भाष्यपूर्वकं वेदान्तञ्च अध्यपीपदन् तदा तत्र ते वदन्ति स्म एकाकी न रमते इति मद्विवाहविषये तदा अहं वदामि स्म द्वितीयाद्वै भयं भवति इति तथापि वदामि स्म भवन्तः श्रीवैष्णवाः तदर्थम् एकाकी न रमते इति युक्तमेव तस्मात् चिदचित् दर्शनं तत् द्वैतं दर्शनं मूलतः विशिष्टाद्वैतं तदनन्तरं तत्त्वत्रितयञ्च भवति तत्र एवं जगज्जीवः ईश्वरः इति परमार्थभेदतः परन्तु नास्माकम् अद्वैतिनां तथा वयं तु एकाकी न रमते इति न द्वितीयाद्वै भयं भवति इत्येवं तात्पर्यम् इति। श्री श्रीनिवास स्वविवाह योगे धनव्ययं भूरि विचिन्त्य धीरः धनव्ययं भूरि विचिन्त्य धीरः। अवधानिनः प्रथमपङ्क्तौ प्रथमं गृहं प्रथमपङ्क्तौ द्वितीयगृहस्य का संख्या तस्य शताधिकं भवति शतम् अधिकं भवेत् दश नाम 84 85 समागतो वा परोक्षप्रिया इव हि देवाः इव अहञ्च मानवोऽपि परोक्षप्रियः सञ्जातः साक्षात् द्रष्टुं न शक्यते भवद्भिरेव द्रष्टुं शक्यं प्रत्यक्षं चक्षुर्वै सत्यम् इति तथा ऋणन्त्वकार्षीत्
ಋಣಂತ್ವಕಾರ್ಷೀತ್ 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 किं बहुवारं वदन्तः सन्ति ऋणम् अकार्षीत् आम्। इतोपि ऋणे सर्वे गुणाः सन्ति। इदानीं क्रेडिट् कार्ड् युगं खलु युगः, तस्मात् क्रेडिट् कार्ड् युगे ऋणमेव भवति। ऋणं पीत्वा ऋणं कृत्वा घृतं पिब इति पूर्वं चार्वाकदर्शनज्ञानां उक्तिः, इदानीमपि तद् राराजते। ऋणन्त्वकार्षीत् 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 परिपूर्णलक्ष्मीवृष्टिं ऋणन्त्वकार्षीत् परिपूर्णलक्ष्मीवृष्टिं ऋणन्त्वकार्षीत् परिपूर्णलक्ष्मीवृष्टिं परिपूर्णवृष्टिप्रदः प्रदो वृष्टिप्रदो जायत राजराज परिपूर्णलक्ष्मी वृष्टिप्रदो जायत राजराज इति समस्या पूर्णं। ऋणन्त्वकार्षीत् परिपूर्णलक्ष्मी पद्यम् अवसितम्। इदानीं दत्तपदे तृतीयं पंक्तिं वदामि। तृतीयां पंक्तिं प्यार किया डर अप्यारात्ति निरोध स्मरति सखा स्मरति सखा स्मरति सखा स्मरति सखा नाकियानि सहगन्ता स्मरति सखा नाकियानि सहगन्ता कैडर्यमिव कैडर्यमिव कैडर् कैडर्यमिव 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 अवधानिनः इदं राजशेखरः ब्रवीति हा, पुरुषवद्योषितोऽपि कवी भवेयुः इति। केनापि पुरुषवद्योषितोऽपि अवधानी भवेयुः इति सन्ति। महती अवधानिनी आसीत्। तत्तादृक् घटिकार्धनिर्मितश्लोकी फणिग्रामणी इति मधुरवाणी प्रायेण 300 वर्षेभ्यः प्राक् रघुनाथनायकस्य आस्थाने विराजमाना शतावधानिनी षड्भाषा कोविदा तस्याः दिशणा असाधारणी आसीत्। धारणाधोरणी च एवमेव आसीत्। वीणावादनकाले 100 समस्याः क्षिप्रं परिपूरयति स्म। ईदृश्यः विदुष्यः आसन्। तस्याः रामायणसारतिलकमिति काव्यं प्रसिद्धमेव। तदनन्तरं तस्याः सपत्नी रामभद्राम्बा आसीत्। सा च शतावधानिनी। पोतकुच्ची सुब्रह्मण्यशास्त्रिणः इति केपि विद्वांसः आसन्। ते मधुराविजयस्य व्याख्यातारः अप्यासन्। तैः एवम् ऊहश्च कृतः। गङ्गादेवी तस्य काव्यस्य कर्त्री, सा च अवधानिनी व्यराजता इति। एवमेव बह्व्यः आसन्। इदानीमपि आन्ध्रप्रदेशेषु अपर्णा बुलुसु अपर्णा इति, तदनन्तरं बालभानुः इति काश्चन स्त्रियः अवधानिन्यः विराजन्ते। प्रभावती इति एकया आन्ध्रमहिलया प्रथमं तेलुगुभाषायाम् अष्टावधानं विहितं। तदनन्तरम् अन्याः समागताः। अत्र नास्ति स्त्रीपुं भेदः अनास्था। अत्र स्त्रीपुं भेदः न विद्यते। स्त्रीपुमित्यनास्तेषा इति कालिदासः एव कथयति। कैडर्यमिव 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 महोदय, पञ्चमपङ्क्तौ तृतीयं गृहम्। कैडर्यनुमिव मनुते पंचम पंक्तौ तृतीयं गृहम्। एकाशीतिः कैडर्यमिवनुमनुते कैडर्यमिवनुमनुते कैडर्यमिवनुमनुते। कैडर्यं नाम करी लीव्स् इति कथयन्ति आङ्ग्लभाषायां। न जाने हिन्द्यां किम् इति तस्य नाम। तस्य संज्ञा का इति ज्ञायते न ज्ञायते। हाँ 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 कडिपत्ता। कन्नडभाषायां करिबेवु इति, तेलुगुभाषायां कर्वेपाकु इति, कर्वापिले इति तमिळुभाषायाम् एवं जाने। इदानीं दत्तपदी समाप्ता। तृतीयं चरणं दत्तं, पादः दत्तौ मया। चित्रकवितस्य कवितायाः तृतीयं
चरणं वच्मि। जयश्रीयजनस्थान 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 जन जयश्रीयजनस्थान जन मान जनमा जनमान जनमान जनमा जनमान जये नये जनमान जये नये जयश्री यजनस्थान जनमान जये नये जनमान जये नये जनमान जये नये। चित्रकविता इति विभागः सभामुद्दिश्य चित्रकविता इति विभागः गृहेपि दुष्करः अत्यन्तं। नाम तत्र इदानीम् अष्टदलपद्मबन्धे तेषु केचन वर्णाः पुनः पुनः आवृत्ताः भवेयुः। अतः दृष्ट्वापि कोशान् आदाय के शब्दाः तत्र योजयितुं शक्याः इत्यादिकं कृत्वा कर्तव्यं भवति। इदं गणेशवर्यैः अवधानाङ्गत्वेन नियोजितं। पूर्व अवधानिभिः न क्रियते। विशिष्य इदमपि काव्यवाचनमपि यस्मात् कस्माच्चन काव्यात् भवन्तः पृच्छन्तु अवधानिनः वदन्ति। इदं संस्कृते कर्णाटभाषायाम् आन्ध्रभाषायामपि तत्तत् साहित्यं यद्यद्वर्तते पृच्छन्ति चेत् ते उपस्थित्य वदन्ति। एतानि अङ्गानि गणेशवर्यैरेव अवधानाङ्गत्वेन निवेशितानि सन्ति। धन्यवादाः। जगद्भोगज जगद्भोग जगद्भोगज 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 जगद्भोगज। द्वितीयपङ्क्तौ चतुर्थं गृहं। द्वितीयपङ्क्तौ चतुर्थं गृहं। द्वितीयपङ्क्तौ जगद्भोगज भाग्याभ जगद्भोगज भाग्याभ। द्वितीयपङ्क्तौ चतुर्थं गृहं। चतुर्थं गृहम् अशीतिः। जगद्भोगज भाग्याभ जगद्भोगज भाग्याभ। भा जगद्भोगज भाग्याभ जगद्भोगज भाग्याभ। जगद्भोगज जगद्भोगज भद्राभ जगद्भोगज भद्राभ जगद्भोगज भद्राभ न भाग्याभ जगद्भोगज भद्राभ जगद्भोगज भद्राभ। आशु कविता। श्रीमन्तः कृपया। भवन्तः रामगिरिदर्शनार्थं गताः। तत्र भवताम् अत्यन्तप्रियाः कालिदासः एव मार्गे दृष्टाः। तर्हि कालिदासमहाकविं दृष्ट्वा भवतां मनसि जायमाना भावना स्वेच्छावृत्तेन वर्ण्यताम्। बहु हृदयङ्गमं वस्तु। अवधानिनः हाँ। द्वितीयपङ्क्तौ चतुर्थगृहस्य संख्या भवद्भिः उक्ता अस्ति। पुनः एकवारं परिशील्य उच्यताम्। द्वितीयपङ्क्तौ चतुर्थं गृहम्। आम्। द्व्यशीतिः। द्व्यशीतिः। द्व्यशीतिः।
कालिदासः मया पृष्टः इति दृष्टः इति दृष्ट्वा किं क्रियते मया इति तात्पर्यं वा? हा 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 कालिदासः दृष्टः रावणस्य आम्। दश शिरांसि आसन् खलु एकं तावत् यथा भवतां वर्तते कण्ठस्य उपरि आमां भवितुमर्हति अन्यानि नव यत् तत्र वामतः कति आसन् दक्षिणतः कति आसन् इति एवमेव पृच्छन्ति इति मत्वैव बहवः कालात् पूर्वमेव यदा अस्मत् शिल्पिनः एवं यवद्वीपं वा बलिद्वीपं वा ब्रह्मद्वीपं वा एवं बहूनां द्वीपानां समवेतरूपेण यद्वर्तते आग्नेय एशिया भागः इति तत्र यदा शिल्पिनः गताः तदा रावणं ते निचखानुः कथमिव इत्येत् शिरसः चतुर्षु दिक्षु एवं चत्वारि शिरांसि भवन्ति स्कन्धस्य तदनन्तरं तदुपरि त्रीणि शिरांसि भवन्ति तदुपरि द्वे तदनन्तरम् एकम् एवं किञ्चिदिव गोपुराकृतौ निर्मितं वर्तते शिल्पं तस्मात् क्लेशः नासीत् एवं सन्तुलनं सर्वथा अभूत् तत्रापि वच्मि यदि एवं पार्श्वतः एव दश शिरांसि भवन्ति स्म तस्मात् इम्बालेन्स् असन्तुलनं भवति इति हेतुनेव सीतापहारः सञ्जातः कथं वा कामुकत्वस्य सिद्धिः कथं वा कामुकत्वस्य अवकाशः बुद्धिभ्रमणेन कामातुराणां न भयं न लज्जा इति स्मृतिभ्रंशात् बुद्धिनाशसङ्गात् सञ्जायते कामः कामात् क्रोधोपजायते क्रोधात् भवति सम्मोहः कथं वा सम्मोहस्य प्राप्तिः एवम् इम्बालेन्स् भवति चेत् असन्तुलितानि शिरांसि एव कामं धर्मविरुद्धं कामं जनयन्ति इत्यपि आदिकविना तात्पर्यीकृत्य एवं रावणस्य शिरांसि कल्पितानि वा इति बहुधा व्यपदेष्टुं शक्यम् इदानीम् आशुकृताम् पुनः काचित् जिज्ञासा वर्तते कति उपधानानि आवश्यकानि स्वापं कथं करिष्यति सः इति रावणस्य शिरांसि आहार्यरूपाणि तस्य सङ्कल्पेनैव चन्द्रमा अपि समागच्छति स्म जलयन्त्रधारायाः एवं नियन्त्रकत्वेन सूर्यश्चापि तस्य वस्त्रातपीकरणे साधनं भवति स्म अग्निश्च तस्य महानसे सूदत्वेन वर्तते स्म एवं दिक्पालाः ज्योतिंषि सर्वाण्यपि एवमेव रावणस्य परिचर्यायां नियुक्ताः यदा आसन् तादृशस्य ब्रह्मणि अपि वक्तुं शक्नुयात् सः मम शिरांसि इच्छालग्नानि भवन्तु नाम इच्छाविलग्नानि च भवन्तु नाम इति कस्मात् हनुमन्नाटके वर्तते ब्रह्मन्नध्ययनस्य नैष समयः तूष्णीं बहिस्तीयताम् अल्पं जल्प बृहस्पते जडमते नैषा सभा वज्रिणः वीणां संहर नारद स्तुतिकथा लापैरलं तुम्बुरो सीतारल्लकभल्लभग्नहृदय स्वस्थो न लङ्केश्वरः इति जगन्नाथस्य रसङ्गादरे च श्लोकोऽयं विद्यते ब्रह्मा साक्षात् चतुर्मुखः तस्य वेदचतुष्टयाध्यापनार्थम् आगच्छति स्म शास्त्रान्तराणां बोधनार्थं बृहस्पतिरपि सुरगुरुः जीवः आगच्छति स्म तदनन्तरं वीणाशिक्षणार्थं नारदः गानशिक्षणार्थं तुम्बुरश्च समागच्छन्ति स्म तेषां सर्वेषामपि इदानीम् इण्टर्व्यू न लभ्यते कस्मात् सीतायां रावणस्य चित्तं विलग्नं व्यग्रञ्च इति प्रतिहारे स्थितः भटः वदति इवं विद्यमाने रावणस्य पराक्रमे शिरसां निभालनञ्च शिरसां निर्वाहश्च सुकृतया भवति इति अनुमातुमलम् इदानीं कालिदासस्य दर्शनार्थं कियान् विघ्नः श्रुतिप्रमाणेन कवीशयन्मया कवीशयन्मया विलोकितं काव्यमतीव सुन्दरं श्रुतिप्रमाणेन कवीशयन्मया विलोकितं काव्यमनुत्तमं विलोकितं काव्यमतीव सुन्दरं विलोकितं काव्यमनुत्तमं तव विलोकितं काव्यमनुत्तमं तव विलोकितं काव्यमनुत्तमं तव विलोकितं काव्यमनुत्तमं तव अनुत्तमं तव
परोक्षभावव्यपनीतचेतसा परोक्षभावव्यपनीतचेतसाधुना व्यपनीतचेतसाधुनात्वमद्यासि धुनात्वमद्यासि धुनात्वमद्यासि अधुनात्वमद्यासि विलोकवस्तु मे पूर्वं श्रुति विलोकवस्तु त्वमत्रासि विलोकवस्तु मे विलोकः नाम नेत्रम् इति तात्पर्यं पूर्वं श्रुतिप्रमाणत्वेन एव तव काव्यानि सर्वाण्यपि मया निशमितानि व्यलोकितानि इदानीं साक्षात् चक्षुःप्रमाणत्वेन चक्षुर्वै सत्यमिति पूर्वमेव यद् मया आभाणि एवमेव त्वं साक्षात्कृतः किं वच्मि बहु कष्टं वक्तुं कस्मात् नेत्रश्रवणयोः अन्तरो महान् यत् श्रुतिपथम् आगतं तद् तथ्यं वा अतथ्यमपि भवितुमर्हति परन्तु नेत्रपथम् आगतं न कदापि वैतथ्यम् अंचति तस्मात् कालिदासः यदि दर्शनवस्तु सञ्जातः दर्शनविषयः सञ्जातः नाम द्वेधा अपि भवितुमर्हति दर्शनविषयो यदा जायते महाकविः तदा महाकवेः परमतात्पर्यं हृदि परिनिष्ठितं भवति इति तस्मात् कालिदासस्य साक्षात्करणम् आवश्यकम् इति कालिदासस्य श्रुत्यनुमेयत्वेन केवलं पल्लवग्राहि पाण्डित्यमिव प्रतिभाति हृद्गतत्वं तु दर्शनेन विना न सिद्ध्यति इति यत्र यत्र तेन पर्यटितं यत्र तत्र तेन विलोकितं यत्र तत्र तेन घ्रातं यत्र तत्र तेन आस्वादितं यत्र तत्र तेन यद्यत् कृतं तत्सर्वमपि अस्माभिः हृदयसात् करणीयं नो चेत् तादृशस्य कवेः भावः कः इति न ज्ञायते तदिदं पद्यतात्पर्यम् इदानीं काव्यवाचनम् द्वयं गतं सम्प्रति शोचनीयता समागम प्रार्थनया कपालिनः कला च सा कान्तिमती कला एतस्त्वमस्य लोकस्य च नेत्रकौमुदी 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 गिरिवर नृपपुत्री तप्तु कामाय दासीत् गिरिवर नृपपुत्री तप्तु कामाय दासीत् त्रिभुवन गुरुरेव ब्रह्मचर्या त्रिभुवन गुरुरेव ब्रह्मचर्या निमित्तं भवति रटति लीला भवति रटति लीला केलिका भवति रटति लीला केलिकां भवति रटति लीला केलिकां केलिकाञ्चानुकल्प्य भवति रटति लीला केलिकाञ्चानुकल्प्य प्रभवति महनीयः
प्रभवति न महनीयः प्रभवति महनीयः योषिदान्तर्यवेत्ता प्रभवति महनीयः योषिदान्तर्यवेत्ता वेत्ता। स्वदेशे विदेशे च धन्यः कविः कालिदासः कथमिव देशे रागे न धन्यतां मंचति। बहु हृदयहारिणी देशगानरूपिणी इयं कविता। यदा मया वंशस्थवृत्तं पूर्वम् आशुकवितार्थम् आदृतं तदा कालिदासस्य पञ्चमसर्ग एव मम हृदये आसीत्। वंशस्थवृत्तस्य परमोत्कृष्टनिर्वाहस्तु कालिदासेनैव आरब्धः इति मन्मतिः। इदमिदानीं वंशस्थछन्दसि निबद्धं तत्पद्यं पञ्चमसर्गगतमेव समायत्तं व्याख्यातुम्। The beauty of Kalidasa is manifolded. He makes his Lord also know the intent of his beloved. हरस्तु किंचित परिलुप्त धैर्यः उमामुखे बिंबफलादरोष्टे व्यापारयामास विलोचनानि. Even the third burning fiery eye of Shiva became dull, soft, sweet, sober and cool in front of Parvati. Kinchit parilupta dhairya. That God who can even make his personal deity shake for a minute, shake for a moment, is the real poet. He is the real poet. If not, he would have become a fanatic, a religious fanatic, and not a seer poet. When Shiva comes in guise of a Vatu, in guise of a brahmachari, and enquires the heart of Parvati, to know the heart of Parvati, then he starts teasing his own personality. Only a great person who is selfless, who is dispassionate, can make himself or herself an object of ridicule. And that Shiva made. Dvayangatam samprati shochaniyatam. There he says, two things on earth are very beautiful. One is you and the other is the beautiful crescent moon. Prarthaniya pinakinah, kapalinaha. Pinakinah iti pathantaram vidyate. These two, you and moon, they on their own accord went to Shiva. He's an nasty fellow who has no great things. He has no mind to restore great things in him. When that being the case, why you are going, why you are falling for Shiva, like it asks. Here, Kuntaka explains, Kapalinaha atyanta tiraskrita rupena shabda prayuktaha ityevam Kuntakena abhyadayi. Kapali means one who feeds with a begging bowl, with arms, by arms, and the begging bowl is half-broken skull. He has not even cared to look into his bare minimum needs. And that being the case, how can you be entertained well? Jugupsavaha Shivaha iti tatparyam. Tatha vidyamanamapi sa kathayati nakama vrittir vachaniyam ikshati. I have loved Shiva. Love needs no reason. And the love of Parvati is so divine, it needs no reason of any sort. In that way, he heralds love, which again is dharmatita, which again is dharma viruddha kamaha. So many dhvanis can be culled from this poem of Kalidasa. Now we shall go to the last round, Nishedakshara. जकारः देशे भयं हितं हान्या धीरापायं हसञ्जय धीरापायं हसञ्जय नेहस्व नाथ कामार्थान् एवमासीत् इदानीं जकारः नेहस्व नाथ अवधानिनः। कामार्थान् अवधानिनः, भवन्तः कालिदासस्य वर्णनां कुर्वन्तः सन्ति। कालिदासः भवतां वर्णनं कृतवान् अहं दृष्टवान्। नैव न अहं मया दृष्टं। कालिदासः गणपतेः गणेशस्य नामापि न स्तौति न न न न अन्यदस्ति, रागेण बालारुणकोमलेन तवास्मि गीतरागेण इत्यपि बहुत्र वर्तते। तर्हि न इदं तु बहु सुन्दरं वर्तते, रागेण बालारुणकोमलेन। नाहं बालः नाहं वरुणः नाहं कोमलश्च। ये जनाः जानन्ति मद्वयस्याः यानि मित्राणि सन्ति ते सर्वे जानन्ति, तानि सर्वाणि जानन्ति च कथमहं कठोरः इति।
या इदानीं वृद्धत्वं जरसाविना इति न, वृद्धत्वं जरसा सह एवं विद्यते मम स्थितिः। तर्हि एते वदन्तः सन्ति सुरद्विपास्फालन कर्कशाङ्गुलिः इति वक्तुं शक्यं वा इति। जकारो निषिध्यते खलु? धकार धकारः प्रथमपङ्क्तौ चतुर्थं गृहं। चतुर्थं गृहं चतुष्षष्टिः समाप्ता। रेफः निषिद्धः। रेफः निषिद्धः। रेफः न्य धन्य तकारः। हाँ तकारः निषिध्यते। तकारः धा धा पुनः तकारः। मन् धन्य धामन् सकारः। धन्य धामन् धन्य धामन् द्वितीयपङ्क्तौ तृतीयं गृहं। हाँ पंचषष्टिः धन्यधामन् सकारः निषिद्धः। म यकारः। ही वकारः। म नकारः। ह धन्यधामन्महीमः। मः। समाप्तं पद्यम्। इदानीं समस्या च पूरिता। लक्ष्मी लक्ष्मी वृष्टिप्रदो जायत राजराजः इति। तदनन्तरं दत्तपद्याः चतुर्थः पादः क्या खलु प्यार किया डर क्या। अप्याराति निरोधा स्मरति सखा नाकी यानि स्मरति सखा नाकी यान सहगंता कैडर्यमिव नु कुरुते कैडर्यमिव नु मनुते कैडर्यमिव नु मनुते कैडर्यमिव नु मनुते मनुते कैडर्यमिव नु मनुते सूपे मां कैडर्यमिव नु मनुते सूपे मां क्या आगन्तव्यं कैडर्यमिव नु मनुते सूपे मां सूपे मां अवधानिनः पञ्चमपङ्क्तौ द्वितीयं गृहं। पंचमपङ्क्तौ द्वितीयं गृहं। पंचमपङ्क्तौ द्वितीयं गृहं चतुरशीतिः कैडर्यमिव नु मनुते सूपे मां क्या दीर्घः खलु। कैडर्यमिव नु मनुते सूपे माम् अक्षिमीलनमेतत् किम् आम् अक्षिमीलनमेतत् किम् गजमीलिकया न वा। अप्याराति निरोधा स्मरति सखा
नाकियान स्मरति सखा नाकियान सह गन्त 18 मात्राः तत्र कैडर्यमिव नु मनुते सूपे मां अवधानिनः आम् वयं युवानः आम् प्रेक्षणीयानि स्थलानि गच्छामः। हा तत्र प्रेक्षणीयं वस्तु किञ्चित् भवनं वा यत्किञ्चित् भवति, हा तत् पृष्ठतः कृत्वा सेल्फी गृह्णीमः। हा हा तर्हि इदानीं प्रेक्षणीयं रमणीयं सुन्दरं किम्, अहं वा पृष्ठतः विद्यमानं वा? आत्मनस्तु कामाय सर्वमिदं प्रियं भवति इत्याह तत्र भवति श्रुतिः। सेल्फ लव नार्सिसिस कॉम्प्लेक्स स्मरति तृतीय पंक्तौ द्वितीयं गृहं सप्तषष्टिः न अष्टषष्टिः कैडर्यमिव नु मनुते सूपे मां अवधानिनः घृतस्य अन्वेषणं कुर्वन्तः सन्ति, सूपः आगतः। न घृतस्य मुक्तये अन्विषन्नस्मि। कैडर्यमिव नु मनुते सूपे मां तृतीय पंक्तौ चतुर्थं गृहं द्व्यशीतिः आमां तृतीय पंक्तौ हाँ अशीतिः कैडर्यमिव नु मनुते सूपे मां कैडर्यमिव नु मनुते सूपे मां विगतपौररासिक्यां सूपे मां विगतपौररासिक्यां क्या सूपे मां विगतपौररासिक्यां। तानीं चित्रकवितायाः चरमः पादः प्रदीयते। जयश्री यजनस्थान जय श्री यजनस्थान जनमान जयेन ये जगद्भोग भद्राभ जगद्भोग च भद्राभ
जनयन्नय जनयन्नयन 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 जनयन्नय जन यन्न जनयन् न जनयन् जन जनयन् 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 अन्येपि केचन नूतनाः प्रयोगाः कृताः जनयन्नज एतैः अवधानिभिः क्वचित् अन्यदेकम् अङ्गं भवति क्वचित् प्रयोगः कृतः यत् काचित् नर्तकी नृत्यति तत्र के भावाः आविष्क्रियन्ते तदाधारेण पद्यरचनं क्रियते तथापि केचन प्रयोगाः कृताः जनयन् प्रायेण परम्परया तु अवधानेषु पुराणवाचनमिति किञ्चित् अङ्गं भवति चेस् क्रीडा अपि भवति चेस् क्रीडा तावत् पश्चात् काले सभ्यानां तत् अवलोकनार्हं न भवति इति कृत्वा पश्चात् काले तत् इदानीं तथा न क्रियते एते यथा सर्वेषामपि आकर्षकं भवतु तादृशविषये बहुधा चिन्त्यमानं भवति इदमपि संख्याबन्धोऽपि नूतनाङ्गत्वेन निवेशितः जनयन्नज जनयन् अज जनयन्नज यन्नज जनयन्नज चतुर्थपङ्क्तौ प्रथमं गृहं चतुर्थपङ्क्तौ प्रथमं गृहं तृतीयपादे द्वितीये गृहे का संख्या दत्ता तया सह 10 योजयतु भवान् तदा समागच्छति जनय जनयन्नज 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 व जनयन्नज व छिव जनयन्नज वच्छिव जनयन्नज वच्छिव जनयन्नज वच्छिव समाप्तं पद्यम् इदानीं कृपया आशुकवितायाः वस्तु दीयताम् श्रीमन्तः कृपया स्वर्गस्थितयोः कालिदासवर्णेकर महोदयोः परस्परवार्तालापः वर्णितः अतिरमणीयम् अतिरमणीयम् श्रीमन्तः ततः पूर्वं संख्याबन्धं पूरयन्तु संख्याबन्धं पूरयामि प्रथमा पङ्क्तिः समाप्ता द्वितीया पङ्क्तिश्च समाप्ता तृतीया च समाप्ता चतुर्थ्यां पङ्क्त्यां चतुर्थी पङ्क्तिः एकं गृहं रिक्तं वर्तते पञ्चमं गृहं रिक्तं वर्तते तत्तु एकसप्ततिः चतुर्थी पङ्क्तिः तत्र पञ्चमं गृहं पञ्चमं गृहं आम् पञ्चमं गृहं खलु चतुर्थं गृहम् एकसप्ततिरित्युक्तम् आम् आम् पूर्वमेव आम् एकसप्ततिः इति उक्तं सर्वाः संख्याः कथयामि इदानीम् उक्तं नूतना संख्या उक्ता इदानीं तत्तु 87 प्रथमगृहे 87 78 चतुर्थ आं 78 तदनन्तरं 66 तदनन्तरं 63 तदनन्तरं 71 72
संख्याबन्धः परिहृतः। संख्याबन्धापेक्षया शतधा सहस्रधा कष्टः चित्रबन्धः। किं कुर्मः, पुण्यैर्यशो लभ्यते, संख्याबन्धः पुण्यवान् तस्मै यशः सम्प्राप्यते, किञ्च दीनदीना भवन्ति चित्रबन्धाः। अस्तु, तेन विलिख्यते तदा ज्ञायते। इदानीं वर्णेकरकालिदासयोर्मध्ये यथा सम्भाषणं प्राचलत् स्वर्गे, तथा किञ्चित् कल्पनं कार्यमिति बहु सुन्दरं वस्तु प्रदत्तं। धन्यवादस्तेभ्यः। इदं भवद्भिः 25 गृहाणि अत्र 370 अनन्तरं काश्मीरेषु दत्तानि खलु। रेट् कथमस्ति इदानीं? किमिव? एतत् 370 नाम काश्मीरेषु एतानि ते गृहाणि पृच्छन्ति स्म। भवन्तस्तु गृहाणि सर्वाणि प्रायेण बहु सुलभमूल्येन लभ्यन्ते। भवद्भिः संख्याबन्धः अवलोकितश्चेत् मार्जयामि, यतोहि इतः परं चित्रबन्धः अत्र लेखनीयः। श्रीकालिदास भवदीय रहस्य विद्यां, श्रीकालिदास भवदीय रहस्य विद्या, श्रीकालिदास भवदीय रहस्य विद्या, रहस्य विद्या, रहस्य विद्या स्वारस्य, श्रीकालिदास भवदीय रहस्य विद्या स्वारस्यमाशु, स्वारस्यमाशु, श्रीकालिदास भवदीय रहस्य विद्या स्वारस्यमाशु विवृणु, स्वारस्यमाशु विवृणु, स्वारस्यमाशु विवृणु, स्वारस्यमाशु विवृणु प्रणयेन मह्यं, स्वारस्यमाशु विवृणु प्रणयेन मह्यं, मत्कृते तव स्वारस्यमखिलं विवृणु इति कवीन्द्राः वर्णेकराः पृच्छन्ति। तदा कालिदासः कथयति, नूनं रहस्यमखिलं भवतो, नूनं रहस्यमखिलं भवता पुरैव, नूनं रहस्यमखिलं भवता पुरैव, नूनं रहस्यमखिलं भवता पुरैव, भवता पुरैव प्रोद्घाटितं जगति, प्रोद्घाटितं जगति रिक्तमिदं मनो मे, प्रोद्घाटितं भवति रिक्तमिदं मनो मे। वर्णेकरमहोदयैः कालिदासरहस्यमिति कालिदासकवेः 100 वाक्यानि, 100 पद्यपादाः स्वीकृत्य समस्यापरिहाररूपेण कृतमेकम् अत्यन्तं मनोरमं काव्यं। तस्य समानं प्रायेण मण्डिकल् रामशास्त्रिणा पार्श्वाभ्युदयम् इत्यादीनि यथा काव्यानि आवेष्टनकाव्यानि वर्तन्ते जनिसेनाचार्यादिभिः रचितानि, तादृशं तस्य स्वारस्यं। कालिदासस्य एकः पादः, तस्मै त्रयः पादाः कविना योज्यन्ते, अथवा पादद्वितयं दीयते चेत् कालिदासस्य स्वीक्रियते, तत्र पादद्वितयेन समायोजनं सर्वं कालिदासस्य प्रशंसात्मकं। तत्र अत्यन्तं रमणीयानि पद्यर्त्यानि नैकानि विलसन्ति। तत् भाग्यं मम यत् आन्तं काव्यं पठितं बहुकालात् निरीक्षणम् आसीत् मम। तत् प्रायेण गतसंवत्सरे वा प्रगतसंवत्सरे एवमासीत् तद्भाग्यं। तस्मात् तयोर्मध्ये यथा कालिदासः तव रहस्यानि कानि कानि तन्मे कृपया विवृणु इति चेत् सर्वमपि रहस्यं त्वयैव रिक्तीकृतं, न मनसि किञ्चिदपि विद्यते। तत्र तात्पर्यं यदा कवेर्मनसि न किञ्चित् विद्यते तदा सहृदये एव सर्वमपि आक्रम्य तिष्ठति इति। अयं सहृदयतल्लजश्च कविमणिर् वर्णेकरः तत्र हृदयं विशेत् इति भावः। काव्यवाचनम्।
अथ क्षमामेव निरस्तविक्रमधीराय पर्येषि सुखस्य साधनं पर्येषि सुखस्य साधनं विहाय लक्ष्मी पतिलक्ष्म विहाय लक्ष्मी पतिलक्ष्म कार्मुकम् जटाधरः सन् जुहुधीः पावकं जुहुधीः पावकम् एकवारं कृपया पठतु पद्यम् अथवा एकवारं गद्यरूपेण पद्यं पठतु रागेण विना अथ क्षमामेव निरस्तविक्रमधीराय स्थिराय पर्येषि सुखस्य साधनं विहाय लक्ष्मी पतिलक्ष्मकार्मुकं रघुवंशे तृतीयः सर्गः जटाधरस्सन् अथ क्षमामेव निरस्तविक्रमो स्थिराय पर्येषि सुखस्य साधनं जटाधरस्सन् जुहुधीः पावकम् किरातार्जुनीयं प्रथमः सर्गः द्रौपद्याः वचनं खलु तदेव भारवि कवन देव यात्रिणां मार्गभारवि कवन देवमार्गिणां भारविर्वदति वह्नि पुत्रिक भारविर्वदति भारविर्वदति वह्नि कन्यया भारविर्वदति वह्नि कन्यया भारविर्वदति वह्नि कन्यया वह्नि कन्यया भाषमाणयमसूनु दुर्गतिं कर्कशेन पद विक्रमेण वा कर्कशेन पदविक्रमेण वा भारवेः किरातार्जुनीयस्य पद्यमिदं द्रौपदी I will explain it in English for the benefit of the rest. When Draupadi feels that Dharmaraja is doing what is unbearable and intolerable, then she comes out with very harsh words. Karkashena pada vikramena, that's what I said in my verse. I had already brought Vamshastha, and that's why I want to bring Rathodata, which meter was not employed in this Avadhanam. She says, what is the use of you being a competent king,
going for asceticism, it is not fair on your part. We Kshatriyas should also always be heroic and vanquish our enemies. What is the message of the Vedas? Yosman dveshti yanchavayan dvishmaha jambe dadami. This is the message of Yajurveda. When we are hated by people whom we hate, we have to vanquish them. We have to completely vanquish them and see to it that our enemy is eradicated forever. When that being not accomplished, what's the use of all this asceticism that is Brahminical? Kshatriya vritti is permitted only, Brahmana vritti is not permitted to Kshatriyas. Even in the Ramayana, the same message goes. When Bharata comes to Rama for making him come back to Ayodhya, and Bharata will go on a protest march, and he literally performs satyagraha. Then Rama says, this is Brahminical, Brahma vrittiriyam, nakshatra vritti. That's why you adhere to your principles. What my father said, I am following, but you should follow what our father opined, what your mother wished. In that way, so Draupadi's intent is to see to it that again Pandavas come back to power, and for which Arjuna is becoming an instrument, and that is how Bharavi comes out with the picture of Arjuna going to Indrakila, and then Shiva blessing him with the weapon, fatal weapon, lethal weapon, Pashupata. Now we shall complete the final round. Already I have given the verses. Dharaniya padyani sarvani nivedya किंचिदिव गच्छद् व्याख्यानरूपेण विवृणोमि तदनन्तरं पृच्छकानां पद्यश्रवणपूर्वकम् अवधानं परिसमाप्यते निषेधाक्षरं निषेधाक्षरे तु भयोत्पादनं कथं वर्तते तत्र भयोत्पादनस्य निग्रहं भवतु इति मम तात्पर्यः भयोत्पादनम् अस्त्येव इदानीम् आगतः कश्चन नेता धार्मिकः शक्तश्च राजा तदर्थं तेन भाव्यं भयोत्पादन निग्रह कार्यः इति देशे भयं हितं हान्या हानिरेव भयं ददाति न अन्यत् हान्या विना भयं न भवत्येव तस्मात् हानिः क्रियते भयेन यदि हान्या विना भयं वर्तते तदा दिव्यं भव्यं भवेन्नाम यथा उपनिषत्सु कथ्यते भीषोऽस्माद् वातः पवते भीषोदेति सूर्यः एवं श्रीमती भीषा या काचित् विद्यते तया भीत्या एव ऋतभीतिः इति कथ्यते वेदेषु ऋतभीत्या एव जगत् सर्वं प्रचलति तादृशी भीतिर्नात्र हानिकारिणी भीता हानिमूला भीतिः भवति हानिकारिणी च भीतिः तस्मादेव देशे भयं हितं हान्या धीरापायं धीराणाम् अपायकारकं भयम् इदम् आपन्नं धीरापायं हसञ्जय कः जयतु हे नाथ त्वं हसञ्जय कथमिव इति उत्तरार्धे वर्तते धीरापायं हसञ्जय नेहस्व नाथ कामान् अर्थान् च न ईहस्व अस्मद्देशनाथः नेता इदानीं कामे वा अर्थेन बद्धादरः धर्मे बद्धादरः तस्मात् धार्मिकी दृष्टिर्यस्य विद्यते तेनेव भयं जेतुं शक्यमिति तात्पर्यं तदर्थं नाथ धर्मार्थान् नेहस्व नाथ धर्मार्थान् नेहस्व नाथ कामार्थान् नेहस्व कामार्थान् धन्यधामन् त्वं धन्यधामासि धन्यधामन् धरा धन्यधामन् महीमः महः नाम उत्सवः क्षणमिति कथयन्ति महीमः नाम मह्याः उत्सवरूपेण त्वम् आगतोऽसि धन्यधामन् तव प्रकाशेन त्वं विराजसे स्वप्रकाशस्त्वमसि तस्मात् धन्यधामन् महीमः त्वं जय हसञ्जय नाम रामायणे महाभारते च कृष्णविषये रामविषये कथनकाले आदिकविना वाल्मीकिना कविब्रह्मणा व्यासेन च अक्लिष्टकर्माणो एताविति कथयतः
एवम् अक्लिष्टकर्मा तु हसन् सर्वं कुरुते पूर्वभाषी स्मितभाषी एवं रामायणे रामस्य विशेषणानि बहूनि भवन्ति तथैव हसन् करोतु सर्वमिदम् अक्लिष्टकर्मत्वेन क्रियताम् इति तात्पर्यं तदिदं पद्यम् इदानीं समस्यापूरणं श्रीश्रीनिवासस्य विवाह श्रीश्रीनिवासस्य इति आरम्भे उक्तं स एव पादः इदानीमपि स्फुरति श्रीश्रीनिवासस्वविवाहयोगे श्रीश्रीनिवासस्वविवाहयोगे धनव्ययं भूरि विचिन्त्य धीरः धनव्ययं भूरि विचिन्त्य धीरः ऋणं त्वकार्षीत् परिपूर्णलक्ष्मी वृष्टिप्रदोजायत राजराजः यदा कलियुगदैवतं वेङ्कटेश्वरः बालाजी इति कथ्यते सः विवाहार्थं व्यचिन्तयत् तदा तस्य निर्धनत्वेन ऋणमकार्षीत् ऋणार्थं धनदमेव अगच्छत् यदा जगाम स तु वृद्धिपूर्वकं धनं प्रादात् वृद्ध्यर्थमेव अस्माभिः तत्र हुण्डी इति कथ्यते खलु गोलके सर्वमपि धनं निक्षिप्यते एव तस्मात् यदा ऋणं कृतं तदैव लक्ष्मी परिपूर्णरूपेण समागता तत्र व्यङ्ग्यरूपेण काचिदपि विद्यते स्फुरत्ता ये ऋणं कृत्वा घृतं पिबन्ति तेभ्यः एव लक्ष्मी समायाति इति इदानीं पश्यन्तु यत्र यत्र ऋणं कुर्मः तत्र श्रीरत्र विद्यते इति भ्रमेण वा सर्वे जनाः समागच्छन्ति तदर्थं मनी अर्न्स् मनी इति न डेफिसिट् अर्न्स् मनी इति तात्पर्यं जातं तत्रापि देवेनापि ऋणं कृतं विवाहार्थं किन्नु वा न कुर्वन्ति गृहिणः पामराः लोकजनाः इत्यपि तात्पर्यं भवति तदर्थं वृष्टिः न कृता तेन वृष्टिर्न अजायत धनवृष्टिरजायत लक्ष्मीवृष्टिरजायत यतः राजराजः इति तात्पर्यम् इदानीं दत्तपद्यान्तु प्यार किया डर क्या इति पदचतुष्टयं प्रदत्तं गीतिच्छन्दसि मया पद्यं परिपूरितं शकुन्तलायाः मनसि का चिन्ता व्यराजत इति प्रश्नः अप्यारातिविनिरोधा तत्र अप्यारा इति प्यार शब्दः समागतः अप्यारातिनिरोधा स्मरति सखा नाकियानि सहगन्ता स्मरति सखा नाकियानि किया इति पदमागतं कैडर्यमिवनु मनुते कैडर्यं नाम तदुक्तमेव पत्रविशेषः सः पत्रशाकः संभारपदार्थत्वेन तस्य आयोजनं भवति कैडर्यम् इति प्रसिद्धं पदं कैडर्यमिव कन्नडभाषायाम् एकः आभाणकः इव विद्यते लोकरूढ्यां वाग्रीतिः एव एवं जागर्ति ಕರಿಬೇವಿನ ಸೊಪ್ಪಿನ ಹಾಗೆ ನಮ್ಮನ್ನು ನೋಡಿದರು ಪದಾರ್ಥ ನಿರ್ಮಾಣೆ ಪದಾರ್ಥ ಪಾಚನಕಾಲೆ ಸಹ ಪತ್ರವಿಶೇಷः आवश्यकः भवति तदनन्तरं क्वथितस्य वा तेमनस्य वा अथवा संभारस्य निर्माणकाले परमम् अपेक्षितं पत्रं तत् परन्तु खादनकाले तत् प्रायेण सर्वदा जनैः बहिः क्षिप्यते केचन आरोग्ये बद्धबुद्धयः तदपि स्वीकुर्वन्ति किन्तु चर्वणावसरे क्लिष्टं भवति इति अहञ्च दूरं करोमि अहञ्च न स्वीकरोमि तत् एवं विद्यमाने कैडर्यमिवनु मनुते सूपे मां विगतपौररासिक्याम् अहं न नागरकवृत्तान्तः इति वात्स्यायनकामसूत्रेषु विद्यते एव तादृशरूपेण नाहं सोफिस्टिकेटेड् अर्बनैट् एवं नारण्यका अस्मि वनचरी एवं सति
सन्दर्भे कथमिव मम अङ्गीकारः कैडेर्यमिव माम् उपेक्षते वा कार्यान्ते निष्प्रयोजकाः भवन्ति वा इति तात्पर्यं तथा पद्यं कृतं। विगतपौररासिक्यामिति क्या। तदनन्तरं चित्रकवितायां तत्र विद्यते एव पद्यं वच्मि। तदनन्तरं गतिः कथं भवति इति वर्णयितुमलं। जयश्री यजनस्थान जयश्री यजनस्थान जयश्री यजनस्थान जन जन जयश्री यजनस्थान जनमान जनमान जये नये जनमान जये नये जनमान जये नये जगद्भोग जगद्भोग जगद्भोगज भद्राभ जगद्भोगज भद्राभ जनयन्नज वद्भव जनयन्नज वच्छिव जनयन्नज वच्छिव इति पद्यं तत्र निरूपयामि। जय श्री यज न स्थान जन मान जये नये जगद्भोग ज भद्राभ जन यन्नज वच्छिव इति पद्यं भवति। अस्य तात्पर्यमेवमस्ति। कालिदासस्य स्तुतिः बन्धस्य निर्बन्धत्वात् कालिदास इति संज्ञाम् अत्र आनेतुम् अशक्यमासीत्। जय त्वं जय हे सुकवे त्वं जय जय श्रीयजनध्यान यजनस्थान श्रीय जय श्रीयजनस्थान त्वं मङ्गलकरस्य यजनस्य यज्ञस्य स्थानमसि इति। कालिदासः ऋषिसदृशः कविः। तस्य काव्यं सर्वमपि सवनवाटीव रमणीयं भवति परमं पवित्रञ्च भवति इति तात्पर्यं। जयश्री यजनस्थान तदनन्तरं जयश्री यजनस्थान जनमान जनानां मान जये नये जनानां माने जये त्वं विश्रुतोऽसि जनमान जये नये सवनस्थानीयोऽसि इति। जनानां भारतीयानां रसिकानां माने जये तस्य काव्यं न केवलं सः विरच्य अविचलां कीर्तिं प्राप किञ्च वयं तस्य काव्यानां व्याख्यानेनापि कीर्तिं प्राप्नुमः। एवं विद्यमाने सति जनमान जये नये जगद्भोगज भोगज भद्राभ तस्य काव्यस्य वस्तु तावत् जगद्भोगज भद्राभ त्वं कीदृशः कविरसि जगति यानि यानि विद्यन्ते भोगवस्तूनि तेषां सर्वेषां मङ्गलायतनं किं वर्तते भद्रत्वं किं वर्तते तत्र भात्वं कान्ति या वर्तते तस्य कान्तेः साकल्यत्वेन त्वमसि इति तात्पर्यं। कालिदासः जगतः कविः। द बेस्ट् आफ् द वर्ल्ड ఈజ్ एन्श्रैन्ड् इन् कालिदास। तदर्थमेव कन्नडस्य महाकविना पूति नरसिंहाचार्यवर्येण एवं कथितं। सः कथयति जगदिदं सुन्दरं जगदिदं रमणीयं जगदिदं पावनं जगदिदं जीवनीयम् इति मम पाठः कालिदासेन प्रदत्तः इति। अस्मद्ग्रामस्य देवालयः मेलुकोटे चलुवनारायणपुर इति यत् कथयन्ति यदुगिरिः इति पुण्यक्षेत्रं विद्यते। श्रीरामानुजवर्याणां पदचिह्नितैः अंकितं पावनं क्षेत्रं। तत्र देवालयः तिरुनारायणः विद्यते। सः देवालयः तथा अयमसौ कविः। एवं देवालयेन कविना च जगदिदं सुन्दरम् इति स्मारितं कवये जगदिदं रमणीयम् इति पाठितं शिक्षितं कवये। तस्मात् जगद्भोगे किं भद्रं मङ्गलं विद्यते किं कान्तिमत् विद्यते इति सर्वं तेन पाठितं तेन संरक्षितम् इति। सौन्दर्यकविः कालिदासः। अत्यन्तं जीवपरः जगत्परः कविः कालिदासः। जगति जीवे च विद्यमानम् ईश्वरं सः आविष्कुरुते। तस्मात् जगज्जीवन भद्राभ जगद्भोगज भद्राभ जनयन् अजवत् शिव त्वं शिव एव
जनयन् सर्वमिदं त्वं जनयन् एवं करोषि इति तात्पर्यं तत्र कर्म ध्वनिमार्गेण ज्ञातव्यः अयम् अंशः इति पद्यस्य तात्पर्यम् इदानीम् अवधानस्य पूर्णधारणादिकानि सर्वाण्यपि समाप्तानि केवलं प्रच्छकानां पद्यश्रावणमेव विद्यते तद्भवतु नाम सर्वेभ्यो नमः। इयं समस्या प्रदत्ता आसीत् वृष्टिप्रदो जायत राजराजः इति। कौत्सेन देयां गुरुदक्षिणां स्रागुपार्जितुं अलकां यियासुः यावद्रघुस्तावदसौ हिरण्यवृष्टिप्रदो जायत राजराजः। मयापि शब्दच्छलत्वेन पद्यमिदं निरमायि। यथा रघुवंशे श्रूयते कौत्सप्रसङ्गे वरतन्तुशिष्यः सः स्वां गुरुदक्षिणां सः दातुकामः रघुम् अभिससार। तदा रघुः तदा मतिमकरोत् अहं धनदेन सह युद्ध्वा अहं धनमानाय्य कौत्सं प्रति प्रददामि इति तम् अवसरं मनसि निधाय इदं पद्यं निर्मितं मया। रघुवंशस्य पञ्चमे सर्गे विद्यमाना कथा अत्र अनुरुद्धा दत्तपदी। मया तु शकुन्तलायाः मनसि किम् आसीत् इति पृष्टवान्। तत्र पदानि प्यार् किया डर् क्या इति पदानि दत्तानि। मया कर्णाटकभाषया प्रसिद्धं मत्तेव क्रीडितं वृत्ते कृतं। कथमप्यार्यमुखोद्गतं मधुवचः पातुं श्रवा उत्सुकौ। कथमपि आर्यमुखोद्गतं दुष्यन्तस्य मुखात् उद्गतं मधुवचः पातुं तस्य वचनानि पुनः श्रोतुं श्रवा उत्सुकौ कर्णौ उत्सुकौ स्तः। परकीया पुनरस्मि। अहं तु परकीया। अत्र कथमप्यार्य अत्र प्यार् शब्दम् आगतं कथमप्यार्य तथा च परकीया पुनरस्मि। अत्र किया मया दीर्घीकृतं की इति। तत्तु गाने प्यार किया तो डरना क्या इति श्रूयते खलु। तथा स्वातन्त्र्यं गायना स्वीकुर्वन्तु नाम। अतः मया उक्तमेव दीर्घमपि स्वीकर्तुं शक्यते इति। परकीया पुनरस्मि मया पालितं। लोचनयुगं तं वीक्षितुं दीपितं। मम लोचनयुगं तं वीक्षितुं दुष्यन्तं पुनः वीक्षितुं दीपितं। मृडरूपो मृगयुः। सः मृगयार्थं तत्र आगतः आसीत्। अतः मृडरूपो डर् इति तत्र आगतं। मृडरूपो मृगयुर् मृगाङ्कवदनां मामत्र बद्ध्वा गतः। स मृगयार्थम् आगतः पुनः मामत्र बद्ध्वा निर्गतः इति तात्पर्यः। प्रवितर्क्यात्मविपाकं तत्र क्या इति आगतं। प्रवितर्क्यात्मविपाकम् एवम् अबला व्योमैकदृष्टिस्थिता इति पद्यं। तत् पद्यस्य परिष्करणार्थं रामकृष्णपजत्ताय तथा शशिकिरणमहोदयैः बहुधा श्रमः मया दत्तं श्रमं तेभ्यः धन्यवादः समर्प्यते। कालिदासप्रशस्त्यै कालिदासमेव आश्रितवान् अहं। मेघदूतस्य प्रसिद्धं पद्यमेकम् उद्धृत्य तस्य यादृशी विपर्यं मत्कृतं तद् उद्बोधयामि। प्रसिद्धमपि पद्यमस्ति मेघदूते। जातं वंशे भुवनवदिते पुष्करावर्तकानां जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोनः दूरबन्धुर्गतोऽहं याञ्छा मोगा वरमदिगुणे नादमे लब्धकामाः। मया गोमूत्रिकाबन्धे निबद्धम् इदं पद्यं। मन्दाक्रान्ते गोमूत्रिका। जातं वंशे भुवनविदिते भाससौमिल्लकानां जानामि त्वां प्रकृतिपुरुषं मेघरूपं गिरश्च। नीतं देशे शिवकविकृतेर्दासताम् इच्छुकानां
बध्नामि त्वां सुकृतपुरुषं मोघवाक् पञ्जरघ्नम्. आहा, अद्भुतम् अद्भुतं पद्यम्. अत्र पादद्वयं बहुमत् कालिदासेनैव स्वीकृतं. जातं वंशे भुवनविदिते यथा आवेष्टनकाव्यरूपेण वा समस्यापूर्णरूपेण वर्णेकरमहोदयेन लिखितं काव्यं कालिदासरहस्यं, तथा भवता कालिदासपदमेव स्वीकृत्य कालिदासपादमेव स्वीकृत्य गोमुत्रिकाबद्धः गीतः. अत्र जातं वंशे भुवनविदिते भाससौमिल्लकाः कालिदासस्य पूर्वाचार्याः इति मालविकाग्निमित्रेण ज्ञातमेव. अत एव जातं वंशे भुवनविदिते भाससौमिल्लिकानां जानामि त्वां प्रकृतिपुरुषं मेघरूपं गिरश्च. सरस्वत्याः प्रकृतिपुरुषः एष कालिदासः मेघदूतरूपेण संवृत्तः. नीतं देशे शिवकविकृतेर्दासताम् इच्छुकानां बहवो वयं कालिदासस्य दासताम् इच्छन्ति. दासतां कालिदासस्य कवयः केन बिभ्रति इति गङ्गादेव्या वाक्यं. गङ्गादेव्या उक्तमेव. बध्नामि तं तादृशं कालिदासं सुकृतपुरुषं मोघवाक् पञ्जरघ्नं बध्नामि. अत्र मेघदूतकारं मोघवाचा बध्नामि इति. अत्र विरोधाभासो अपि दृश्यते. आहा, पञ्जरशुकैव तं बध्नामि पद्यपञ्जरे इति. सुन्दरः सुन्दरः, सुन्दरी कल्पना च. अत्र गोमुद्रिकायां प्रतिपादं द्वितीयम् अक्षरं आल्टर्नेटिव् लेटर् एवं अनुपतति सर्वत्र. बन्धः कृतः. तद् विलिख्य प्रदर्शयतु. तदन्तरे अवधान उत्तराङ्गकार्यं किमपि अस्ति चेत् कार्यक्रमपट्टिकायां दृश्यते, तेन समापयितुं शक्यं. मया आहत्य कति प्रश्नाः कृताः इति भवद्भिः धारणया वक्तव्यम्. तदैव पूर्वमुक्तम्, अप्रस्तुतप्रसङ्गिनां प्रश्नेषु धारणत्वं नास्ति इति, असाधारणत्वम् अस्ति इति. गोमुत्रिकाबन्ध इति कश्चन चित्रबन्धः यदा गौः प्रसरति मार्गे, गच्छन् यदि मूत्रविसर्जनं कुरुते तदा मेहते, तदा यथा गच्छति मूत्रधारा जिग्ज़ैग् पैटर्न् इति कथयन्ति खलु, एवमेव पद्यस्य गतावपि अक्षराणां भ्रमणं भवति इति तात्पर्यं. भोजराजः सरस्वतीकण्ठाभरणे नैकेषां चित्रस्वरूपाणां चित्रप्रकाराणां कामधेनुरिव गोमुत्रिकाबन्धः विराजते इति मम वयस्येन विदुषा शङ्करराजारामन् पुत्रेण चित्रनैषधम् इति काव्यमेव व्यरचि, यत्र तु समग्रं काव्यं गोमुत्रिकाबन्धे विद्यते. असाधारणः क्रमश्च सः. तथा नैके कवयः सन्ति, भिन्नवृत्त भिन्नभाषा गोमुत्रिका इत्यादीनि बहुविधानि चित्राणि मया निर्मितानि. तत्र एकस्मिन् वृत्ते चित्रबन्धरूपेण गोमुत्रिकायाः निर्माणम् एकः पक्षः, किञ्च भिन्ने भिन्ने वृत्ते भिन्नभाषासु एवमेव बहुधा कर्तुं शक्यते. तथैव गोमुत्रिकाबन्धे अन्येषां बन्धानामपि समायोजनम् एवं बहुधा कर्तुं शक्यं. तथा संस्कृतभाषायाः शक्तिरियं. यथा संस्कृतभाषया उज्जीविताः देशभाषाः सन्ति, कर्णाट तेलुगु इत्यादयः भाषाः, तास्वपि भाषासु एवं चित्रकाव्यं जागर्ति.
तत्र सर्वत्रापि संस्कृतानुरोधेन एव प्रचलति। एवं संस्कृतभाषायाः बौद्धिकी शक्तिः कीदृशी इत्यपि ज्ञायते। कृपया पठ्यताम्। अत्र प्रथमतृतीयपादौ निरूपितौ यत्र जातं वंशे भुवनविदिते भाससौमिल्काम् इत्यत्र प्रथमः पादः। अत्र नीतं देशे यत्र यत्र जातं प्रथमपादे सञ्जातं तत्र तृतीये नीतम् इत्यत्र दृश्यते। तकारः द्वावपि पादौ दृश्यते। जातं वंशे जात् एवमपि पठितुं शक्यम्। जातं वंशे भुवनविदिते भास सौमिल्लकानां सौमिल्लकानां सौमिल्लकानाम् इत्येवम्। जातं वंशे भुवनविदिते भास सौमिल्लकानां नीतं देशे शिवकविकृते दासतामिच्छुकानाम् एवमपि उत्तरार्धः। तैः पृच्छकैः अपि स्वकीयं पद्यम् अत्रैव पूर्णं कृतम्। धन्यवादाः। धन्यवादाः सर्वेषां। सम्प्रति ईदृशप्रतिभायाः सम्माननस्य इयं वेला। वस्तुतः गतवर्षे एव अस्माकं विश्वविद्यालयपक्षतः आर् गणेश महोदयानां कृते जीवनवृत्तिपुरस्कारः प्रदत्तः आसीत्। कैश्चित् कारणैः ते अत्र सम्प्राप्तुम् असमर्थाः आसन्। तद्व्याजेन अद्य पुनः तेषाम् अष्टावधानमपि अस्माभिः आयोजितं, पुनश्च सम्माननमपि आयोज्यते। अहम् अस्य विश्वविद्यालयस्य कुलगुरुमहोदयान्, आचार्य वर्खेडी महोदयान्, पुनः वैद्यनाथ ट्रस्ट एतेषां द्वारा अपि प्रायोजितं वर्तते, तेषां प्रतिनिधित्वेन शर्मा महोदयः उपस्थिताः, तानपि सम्प्रार्थये। पुनश्च अद्यतनकार्यक्रमस्य प्रमुखातिथयः रजनीशशुक्लमहोदयः, तानपि प्रार्थये। विश्वविद्यालयस्य राष्ट्रीयपुरस्कारः अयं प्रतिवर्षं विदुषः कृते प्रदीयते। गतवर्षे अयं पुरस्कारः चतुर्भ्यः प्रदत्तः आसीत्। तेषु अन्यतमाः आसन् आर् गणेश महोदयाः। तेभ्यः इदानीं विश्वविद्यालयपक्षतः पुरस्कारोऽयं प्रदीयते। वस्तुतः केवलम् एकेन श्लोकेन अहम् अत्र समापयामि, नाधिकं वच्मि। शिवमहिम्नस्तोत्रे ईशस्तुतिनिमित्तमेकं पद्यमागतमस्ति, तत् केवलं स्मृतवान् अहम् एतेषां प्रतिभां दृष्ट्वा। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी यत्र मूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईशपारं न याति। तादृशाः अनुपमाः गुणाः एतेषु वर्तन्ते। तेषां सम्माननेन वयमेव नूनं भाग्यशालिनः। सम्प्रति तेषां सम्माननं भविष्यति। वेदमन्त्रं गायन्ति अस्माकं छात्राः। भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षाभिर्जाजतराः स्थिरैरङ्गैस्तुष्टुवाग्गुतस्तनु
बिर्व्यासे माहि देवाहि तन् जदायुः शतमिन्नो शारदो अन्तिदेवा जतरा नश्चकरा जरसन्तनूनां पुतरासो जतरा पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमादितिर्माता सा पिता सा पुत्रः विश्वे देवा आदितिः पञ्चजना आदितिर्जातमादितिर्जानतवं मा हरिः ॐ मा। धन्यवादः। प्रतिवर्षम् अयं पुरस्कारः प्रदीयते। गतवर्षे विश्वविद्यालयपक्षतः एषः पुरस्कारः एतेषां कृते उद्घोषितः आसीत्। अद्य सः समर्पितः। अष्टावधानिन् तव काव्यबन्धे संलग्नचित्ताः वयमेव बद्धाः सौभाग्यमेतत् यदिदं हि दृष्टम् अष्टावधानं हृदयेन सर्वैः। अद्य अस्माभिः हृदयेन दृष्टं वर्तते अवधानं, नितरां वयं बद्धाः। धन्यवादाः सर्वेषां पृच्छकानां कृते, अवधानी महोदयानां कृते च। सम्प्रति प्रमुखातिथयः शुक्लमहोदयः सम्प्रार्थ्यन्ते अस्माकं कृते उद्बोधनं कर्तुम्। इस महनीय अवसर पर मैं तो तूष्णी भाव को प्राप्त हूं, क्योंकि हम सब जब ऐसे कार्यक्रमों में होते हैं तो जो दुनिया ने कल्पनाएं बताई थी कि भारतीय कल्पना करते हैं, हम उनका अनुभव करते हुए, प्रत्यक्ष करते हुए भारतीय मेधा, भारत की जो सनातन ज्ञान परंपरा है उसको प्रत्यक्षीकृत करते हैं। ऐसे ही एक कार्यक्रम में हम सब उपस्थित हैं, तो मैं सबसे पहले प्रणति निवेदन करता हूं, प्रणाम निवेदन करता हूं डॉक्टर आर गणेश महोदय को कि हम अपनी सारी आर्ष परंपरा का अनुभव आपके माध्यम से प्राप्त कर सके। जब मुझे आमंत्रित किया था, अग्रज हैं, मैं कहूँगा आमंत्रित नहीं किया था, आदेश दिया था कुलगुरु प्रोफेसर वरखेड़ी ने, तब मुझे सिर्फ इतना था कि संस्कृत सप्ताह के कार्यक्रमों में एक कार्यक्रम है, लेकिन ये इतना पवित्र है, इतना हमें अपने मूल की ओर लौटाने वाला है, और मूल की ओर लौटाते हुए भविष्य की ओर कदम बढ़ाने की प्रेरणा देने वाला है, इसकी कल्पना नहीं की थी। अनवधान करने वाले 8 हों या 100 हों, अवधान पूर्वक लक्ष्य की प्राप्ति करना शायद यही मनुष्य होने का लक्षण है। श्रीमद् भागवत में स्वयं व्यास कहते हैं, सृष्ट्वा पुराण विविधान्य जयात्म सत्या वृक्षान पशु सरीसृप खगान दंसान तस्मात् तुष्ट हृदय पुरुषम विदाय ब्रह्मावलोकधिषणम मुदमापदेव। और ये ब्रह्मा का चिंतन हमारी अवधान प्रक्रिया का लक्ष्य है, अर्थात समस्त सृष्टि का सभी प्रकार की चैतसिक वृत्तियों को बिना किसी विक्षेप के आपस में गुंफित करते हुए
एक सृजनात्मक परिणाम तक देने की प्रक्रिया है भारत में साधना। इसलिए ज्ञान की विविध धाराओं का दुनिया भर में जैसा भी उपयोग हो, अंततः वो क्रिया और प्रक्रिया के मैकेनिकल रूल पर ही चलती है। भारत की ही परंपरा है जिसमें प्रत्येक क्रिया फलवान होती है, प्रतिक्रियावान नहीं होती है। क्रिया होगी तो फल होगा। फल तभी है जब वह फलनाश के हेतु को साथ लेकर के नहीं चलता है। कोई कर्म फल तक पहुंचता है, सफलता को प्राप्त करता है, यानी उसने फल के नाश के जो हेतु थे उन हेतुओं को तिरोहित करते हुए, उनका नैराश्य करते हुए, उनको निरस्त करते हुए श्रेष्ठ से श्रेष्ठतर की ओर संभावनाओं के द्वार खोले हैं। इसीलिए प्रलय भी खिल अंश छोड़ करके जाता है। प्रलय अगर कोई क्रिया है तो वह भी खिल अंश छोड़ करके जाता है सृष्टि की नई संभावनाओं के। एक क्रिया संवाद, पहेली, चित्र, गायन, मानवीय मेधा के इस दृष्टि से कहा जाए तो साहित्य, संगीत, कला। और कला कौन सी? तो कलन की कला। कलन की कला यानी काल की गणना की कला, काल की गति को जानने की कला, जिसको आजकल अर्थमेटिक के रूप में जाना जाता है, काल को गिनने की कला। इन सबको एक साथ लेकर के एक परिणाम तक पहुंचाना, यह केवल और केवल संस्कृत की परंपरा में संभव है। दुनिया की अन्य किसी परंपरा में साहित्य, संगीत, कला और कला में संगुम्फित विज्ञान और तकनीक, इनको लेकर के आगे बढ़ने की संभावनाएं नहीं है। और इसीलिए सकल पुरुषार्थों की सिद्धि का कोई सभ्यता बनती है तो संस्कृत की परंपरा से निःसृत होती है। आज सिर्फ हम भारतीयों के लिए यह परंपरा महत्वपूर्ण नहीं है, यह परंपरा महत्वपूर्ण है संपूर्ण विश्व के लिए। अपने नाश के उपकरणों को रोज खोजता हुआ यह संसार कुछ पागलों की प्रतिक्रिया का इंतजार कर रहा है अपने बने रहने तक के लिए, और वो क्षण कब आएगा मालूम नहीं है। इस प्रकार के संतरास की जो दुनिया है, इसमें उस प्रकार की ही सभ्यता दृष्टि की आवश्यकता है। हम उसे सस्टेनेबल डेवलपमेंट का सिविलाइजेशनल मॉडल सामान्य तौर पर कह रहे हैं, लेकिन वस्तुतः सिर्फ सस्टेनेबल डेवलपमेंट की जब हम बात करते हैं, सस्टेनेबिलिटी की बात करते हैं, तो उसकी भी सीमाएं हैं। काल लंबा होगा लेकिन काल सीमित होगा। यह सृष्टि असीमित काल तक ऐसी ही हो, और यह सृष्टि यदि तिरोहित होती है तो फिर ऐसी ही प्रकट हो। इस प्रकार की सभ्यता दृष्टि की जो आवश्यकता है, वो सभ्यता दृष्टि की आवश्यकता उसी परंपरा में हो सकती है जिसमें अपने सकल कर्मों के फल के रूप में मनुष्य मित्रों के उदय और शत्रुओं के शत्रु बुद्धिनाश के रूप में देखता है। मित्रस्तु उदयस्तव शत्रुणाम बुद्धिनाश की जो हमारी परंपरा है, शत्रुनाम बुद्धिनाशस्तु मित्राणाम अभयस्तव उदयस्तव, यह एक सभ्यता दृष्टि है और यह विलट सभ्यता दृष्टि है। इस सभ्यता दृष्टि को पाने का एकमात्र रास्ता है, वह संस्कृत वांग्मय से जाता है, जो ज्ञान और कर्म के बीच क्रिया और फल की तो निर्मित करती है, प्रतिक्रियाओं की निर्मित नहीं करती है। प्रतिक्रियाओं से मुक्त विश्वगर बनाना है और सगुण सकारात्मक दिशा में बढ़ने वाला विश्व बनाना है। मनुष्य की सारी कमजोरियों, मोह मद मात्सर्य, इनके होते हुए भी इन सबका समायोजन किस प्रकार श्रेष्ठ से श्रेष्ठतर की ओर किया जा सके, इसकी परंपरा केवल और केवल, यद्यपि हिंदी विश्वविद्यालय का कुलपति हूँ और इस नाते हिंदी की पढ़ाई करने की जिम्मेदारी मेरे ऊपर है, लेकिन हिंदी की पढ़ाई मैं उतनी ही कर सकता हूँ जितना उसने अपनी माँ संस्कृत से प्राप्त किया है। यदि यह संपूर्ण भाषाएं
इस संस्कृत की सभ्यता परंपरा को स्वीकार करके साहित्य सृजन और भाषा निर्माण और भाषाई व्यवहार करती हैं, तो निश्चित रूप से हम जिस कारण से दुनिया देख रही है कि विश्वगुरु भारत बनेगा तो दुनिया बदलेगी, वास्तव में हम सच्चे विश्वगुरु बनेंगे और पूरी दुनिया को त्राण देने की जो हमारी भूमिका है, त्राता की जो हमारी भूमिका है, जिस रूप में दुनिया देख रही है, इसको चरितार्थ कर सकेंगे। इसी के साथ पुनः आचार्य आर गणेश जी के चरणों में प्रणति निवेदन करते हुए और संस्कृत विश्वविद्यालय के कुलगुरु, मेरे अग्रज और मार्गदर्शक भी प्रोफेसर वरखेड़ी के प्रति कृतज्ञता ज्ञापित करते हुए आप सब के प्रति धन्यवाद ज्ञापित करते हुए कि इतने अच्छे एकतानता के कार्यक्रम के साथ, जिसमें सिम्फोनी भी है, सम्मिति भी है, सामंजस्य भी है, हारमोनी है, उसके बाद करकस्व ध्वनि सुनने के लिए आपने जो धीरज दिखाया है उसके लिए धन्यवाद देते हुए अपनी बात को समाप्त करता हूँ। धन्यवादः। सम्प्रति अध्यक्षाः कुलगुरुवर्याः प्रार्थ्यन्ते उद्बोध्य कार्यक्रमस्य। क्षमां प्रार्थये। अध्यक्ष भाषणं विना कार्यक्रमः न समाप्यते। आचार्य गणेश महोदय, भवता कालः कवलीकृतः। अधिकं न वच्मि। अयं हि संस्कृतोत्सवः, इदं हि संस्कृतस्य वैभवम्। अनुपमं संस्कृतस्य वैभवम्, इसका कोई तुलना नहीं मिलती। अद्य मे सफलं मनः, बहुकालात् काङ्क्षितः कार्यक्रमः अत्र जातः। बुद्धिः विशाला प्रतिभा ह्यपूर्वा, बुद्धिर्विशाला प्रतिभा ह्यपूर्वा, गणेश सिद्धि कुछ है, गणेश सिद्धि फलितात्र वेद्या, वर्णेकरीयं हृदयं हि पूर्णं, सकालिदासोद्य तृषां व्यलोकि, सकालिदासोद्य दृशा व्यलोकि। अधिकं न वच्मि। अद्य कालिदास विश्वविद्यालयस्य कार्यक्रमोऽयं कालिदासगृहे आधुनिककालिदासस्य गणेशमहोदयस्य अवधानेन संपूर्णः जातः। मैं हृदयपूर्वक अपने भ्राता आचार्य रजनीश जी को धन्यवाद देता हूँ। उन्होंने बहुत ही श्रमपूर्वक यहाँ आए। उनका स्वास्थ्य ठीक नहीं है आज, लेकिन पूरे दिन हमसे हमारे साथ बैठे हैं। और तथैव दूर से मुकुल जी आए हैं और हमारे इतने बड़े बड़े विद्वान। गणेश जी, मैं आपको बता रहा हूँ, यहाँ हमारे पंक्तियाँ में बहुत सारे कवियत्रियाँ हैं, बहुत सारे कवि हैं, संस्कृत के बड़े बड़े विद्वान हैं। इतने अत्यंत कौतुक से छात्र भी यहाँ आए हैं। तो आपका ये कार्यक्रम, मैं बताता हूँ, ये कार्यक्रम का संख्या उनको पता नहीं है। 1050 के ज़्यादा अष्टावधान कार्यक्रम उन्होंने किया है, 1000 के ज़्यादा। मेरा और एक अभिलाषा है, हमारे छात्रों में से कभी कभी 5 साल के बाद एक छात्र कोई अष्टावधान किया तो हमारा कार्यक्रम यशस्वी। धन्यवादः। सम्प्रति एकेन वाक्येन सर्वेषां कृते धन्यवादम् उक्त्वा एकतामन्त्रेण वयं कार्यक्रमस्य समापनं कुर्मः इति सूचयामि। यं वैदिका मन्त्रदृशः पुराणाः इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन्
यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन्निति बौद्धजैना सच्छ्रीयकालेति च सिक्खसन्तः शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः। सर्वेषां कृते भूरिशः धन्यवादाः। सर्वेपि अत्र सम्प्राप्य कार्यक्रमम् इमम् आस्वादितवन्तः। भूयो भूयः धन्यवादान् उक्त्वा विरमामि। धन्यवादाः। अ, 21 तारखेला संस्कृत सप्ताहाच्या समापनाचा कार्यक्रम आहे विदर्भ साहित्य संघात 2 वाजता. सर्वांना नम्र विनंती आहे, या सप्ताहांतर्गत घेतलेल्या स्पर्धांकरिता आपणही पुन्हा यावे व स्पर्धकांचे पारितोषिक वितरण होत असताना त्यांचा उत्साह वाढवा. फाइट करून येतो ना